ஸ்ரீ குருபியோ நமஹ. சர்வரோக நிவாரணியும் சகல காரிய சித்தி தர வல்லதுமான ஸ்ரீமன் நாராயணியம் தியான ஸ்லோகம். சுக்லாம் பரதரம் விஷ்ணும் சசிவர்ணம் சதுர்புஜம் பிரசன்னவதனம் தியாயேத் சர்வ விக்னோபசாந்தயே. குருர் பிரம்மா குருர் விஷ்ணு குருர் தேவோ மகேஸ்வரக குரு சாக்ஷாத் பரபிரம்மா தஸ்மை ஸ்ரீ குரவே நமக. சரஸ்வதி நமஸ்துப்யம் வரதே காமரூபிணி வித்யாரம்பம் கரிஷ்யாமி சித்திர் பவத்து மே சதா. சர்வமங்கள மாங்கல்யே சிவே சர்வார்த்த சாதிகே शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तुते। शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमं शिवमार्गप्रणेतारं प्रणतोऽस्मि सदाशिवं। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्ग्रये। पीताम्बरं करविराजितशङ्खचक्रं कौमोदके सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। नारायण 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 नारायण। श्रीहरये நமக. கோபிகா ஜீவனஸ்மரணம் கோவிந்த கோவிந்தா. தசகம் 41. பூத்தனா தேகதாகக கிருஷ்ண லாலன ஆஹ்லாதக ச. பூத்தனையின் உடலை எரித்தலும் கண்ணனை கொண்டாடி மகிழ்தலும். விரஜேஸ்வர சௌரிவச்சோ நிஷம்ய சமாவ்ரஜன்னத்வனி பீதசேதாக நிஷ்பிஷ்ட நிஷேஷதரும் நிரீக்ஷ்ய கஞ்சித் பதார்த்தம் சரணம் கதஸ்வாம் நிஷம்ய கோபி வச்சனாதுதந்தம் சர்வேபி கோபா பயவிஸ்மயாந்தாக त्वत्पातितं घोरपिशाच देहं देहुर्विदूरेत कुटारकृत्तं त्वत्पीतपूतस्तन तच्छरीरात् समुच्चलन्नुच्चतरो हि धूमः शङ्कामदादागरवः किमेष किं चान्दनो गौल्गुलवोऽथवेति मदङ्गसङ्गस्य फलन्न दूरे क्षणेन तावद्भवतामपि स्यात् इत्युल्लपन्वल्लवतल्लजेभ्यस्त्वं पूतनामातनुता सुगन्धिम्। चित्रं पिशाच्यानकतः कुमारश्चित्रं पुरैवा कतिशौरिनेदम् इति प्रशंसन् किल गोपलोको भवन् मुखालोकरसेन्यमाक्षीत्। दिने दिने तत्प्रतिवृद्धलक्ष्मीरक्षीणमाङ्गल्यशतो व्रजोऽयं भवन्निवासादैवासुदेव प्रमोदसान्द्रः परितो विरेजे। गृहेषु ते कोमलरूपहासमितः कथा सङ्कुलिता कमन्यक वृत्तेषु कृत्येषु भवन् निरीक्षा समागताः प्रत्यहमत्यनन्दन्। अहो कुमारो मयि दत्त दृष्टिस्मितं कृतं मां प्रतिवत्सकेन ये ह्येहि मामित्युपसार्य पाणि त्वयीश किं किं न कृतं वधूभिः। भवद्वपुस्पर्शण कौतुकेन कराकरं गोपवधूजनेन नीतस्त्वमाताम्रसरोजमाला व्यालम्बिलोलम्बतुलामलासीः। निपाययन्ति स्तनमङ्कगं त्वां विलोकयन्ति वदनं हसन्ति दशां यशोदा कथमान्न बीजे सतादृशः पाहि हरे गदन्मां। श्रीहरये நமக. கோபிகா ஜீவனஸ்மரணம் கோவிந்த கோவிந்தா. தசகம் 42. शकटासुर நிகிரஹ शकटासुर வதம். கதாபி ஜன்மக்ஷதினே தவ பிரபோ நிமந்திரித ஜ்ஞாதி வதூமஹீசுரா மகானசஸ்த்வாம் சவிதே நிதாய सा महानसादौ ववृते व्रजेश्वरी ततो भवत्राण नियुक्त बालक प्रभीति संक्रन्दन संकुलारवैः विमिश्रमश्रावि भवत्समीपतः परिस्फुटद्दारु चटच्चटारवः ततस्तदा कर्णन सम्भ्रमश्रम प्रकम्पि वक्षोज भरा व्रजाङ्गणाः भवन्तमन्तददृशुः समन्ततः विनिष्पतद्दारुण दारुमद्यगम् शिशोरको किं किमभूतिदित्रुतं प्रदाव्यनन्दः पशुपाशभूसुराः भवन्तमालोक्य यशोदया धृतं समाश्वसन्नश्रुजलार्द्रलोचनाः कस्कोऽनु कौतस्कुत एष विस्मयो विशङ्कटं यच्चकटं विपाटितं न कारणं किञ्चिदिहेति ते स्थिता स्वनासिका दत्तकरास्त्वदीक्षकाः कुमारकस्यास्य पयोधरार्तिनः प्ररोदने लोलपदाम्बुजाकतं मया मया। दृष्टमनो विपर्यगात् इतीशते पालक बालका जगुः भिया तदा किञ्चिदजानतामिदं कुमारकाणामतिदुर्घटं वचः भवत्प्रभावा विदुरैरितीरितं मणागिवाशङ्क्यत दृष्टपूतनैः प्रवालताम्रं किमिदं पदं क्षतं सरोजरम्यौ नु करौ विरोजितौ इति प्रसर्पत् करुणातरङ्गिता स्त्वदङ्गमापस्पृशुरङ्गणा जनाः। अये सुतं देहि जगत्पते कृपा तरङ्गपातात् परिपातमद्य मे इति स्म सङ्गृह्य पिता त्वदङ्गकं मुहुर्मुहुश्लिष्यति जातकण्टकः अणुनिलीनः किल हन्तुमागतः सुरारिरेवं भवता विहिंसितः रजोऽपि नो दृष्टममुष्य तत्कथं सशुद्धसत्त्वे त्वयि लीनवान् ध्रुवम् प्रपूजितैस्तत्र ततो द्विजातिभिर्विशेषतो लम्बितमङ्गलाशिषः व्रजन्निजैर्बाल्यरसैर्विमोहयन् मरुत्पुराधीशरुजां जहीहि मे। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। दशकं 43 तृणावर्त वदः त्वामेकदा गुरुमरुत्पुरनाथ ओडुं गाढाधिरूढगरिमाणमपारयन्ति माता निधाय शयने किमिदं बतेति ध्यायन्त्यचेष्टत गृहेषु निविष्टशङ्का तावद्विदूरमुपकर्णित घोरघोषव्याजृम्बिपांसु पटली परिपूरिताशक वात्यावपुः सकिल दैत्यवरस्तृणावर्ताख्यो जहार जनमानसकारिणं त्वाम् उद्दामपांसु तिमिराकत दृष्टिपाते द्रष्टुं किमप्यकुशले पशुपाललोके हा बालकस्य किमिति त्वदुपान्तमाप्ता माता भवन्तमविलोक्य भृशं रुरोद। तावत् सदा नववरोऽपि च दीनमूर्तिर्भावत्कबारपरिधारणलूणवेगः सङ्कोचमाप तदनुक्षतपांसु घोषे घोषे व्यतायत भवज्जननी निनादः रोदोपकर्णनवशादुपगम्य गेकं क्रन्दत्सु नन्दमुखगोपकुलेषु दीनः त्वां दानवस्त्वकिल मुक्तिकरं मुमुक्षुस्त्वय्यप्रमुञ्चति पपात वियत्प्रदेशात् रोदाकुलास्तदनुगोपगणा बहिष्टपाषाणपृष्ठभुवि देहमतिस्तविष्ट प्रैक्षन्त कन्त निपतन्तममुष्य वक्षसि अक्षीणमेव च भवन्तमलं हसन्तं ग्रावप्रपातपरिपिष्टगरिष्ठदेह भ्रष्टासु दृष्टदनुजोपरि दृष्टहासम् आज्ञानमम्बुजकरेण भवन्तमेत्य गोपाददुर्गिरिवरादिव नीलरत्नम् एकैकमाशु परिगृह्य निकामनन्दन्नन्दादि गोपपरिरब्ध विचुम्बिताङ्गम् आदातु काम परिशङ्कित गोपनारी हस्ताम्बुज प्रपतितं प्रणुमो भवन्तम् भूयोऽपि किन्नु कृणुमः प्रणतातिहारी गोविन्द एव परिपालयतात् सुतं नः इत्यादि मातरपितृप्रमुखैस्तदानीं सम्प्रार्थितस्त्वदवनाय विभो त्वमेव वातात्मकं दनुजमेव मयि प्रधून्वन् वातोद्भवान् मम गदान् किमु नो धुनोषि किं वा करोमि पुनरप्यनिलालयेश निःशेषरोगशमनं मुकुरर्तये त्वां। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। தசகம் 44 நாமகரணம் ஜாதக பல கத்தனம் ச பெயர் சூட்டுதலும் ஜாதகத்தின் பயன் கூறுதலும். கூடம் வசுதேவ கிரா கர்த்தும் தே நிஷ்கிரியஸ்ய சம்ஸ்காரான் ஹிருத்கத ஹோரா தத்வோ கர்கமுனிஸ்த்வத்கிருஹம் விபோ கதவான் நந்தோத நந்திதாத்மா விருந்திஷ்டம் மாணயன் நமும் யமினாம் மந்தஸ்மிதார்ദ്രமூச்சே த்வத்சம்ஸ்காரான் விதாத்துமுத்சுகதீஹி யதுவம்சாச்சாரியத்வா சுனிபிருதமிதமார்ய कार्यमिति कथयन् गर्गो निर्गत पुलकश्चक्रे तव साग्रजस्य नामानि कतमस्य नाम कुर्वे सहस्रनाम्नो ह्यनन्तनाम्नो वा इति नूनं गर्गमुनिश्चक्रे तव नाम नाम रहसि विभो कृषिधातुनकाराभ्यां सत्तानन्दात्मतां किलाभिलपत् जगदकर्षित्वं वा कथय दृशिः कृष्ण नाम ते व्यतनोत् अन्यांश नाम भेदान् व्याकुर्वन् अग्रजे च राम। रामादीन् अतिमानुषानुभावं न्यगदत्त्वाम् अप्रकाशयन् पित्रे। स्निह्यति यस्तव पुत्रे मुह्यति सणमायिकैः पुनः शोकैः दृह्यति यः स तु नश्येदिति अवदत्ते महत्त्वं ऋषिवर्यः। जेष्यति बहुतर दैत्यान् नेष्यति निजबन्धु लोकममलपदं श्रोष्यति सुविमलकीर्तिरस्येति भवद्विभूतिमृषिरुचे। अमुनैव सर्वदुर्गं तरितास्तकृतास्तमत्र तिष्ठध्वं हरिरेवेत्यणबिलपन्नित्यादि त्वामवर्णयत्स मुनिः। गर्गेत निर्गतेऽस्मिन् नन्दितनन्दादिनन्द्यमानस्त्वं मद्गदमुद्गत करुणो निर्गमय श्रीमरुत्पुराधीश। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। दशकं 45 बाललीला। अयि सबल मुरारी पाणिजानुप्रचारैः किमपि भवन भागान् भूषयन्तौ भवन्तौ चलितचरणकञ्जौ मञ्जु मञ्जीरशिञ्जा श्रवणकुतुकबाजौ चेरतुश्चारुवेगात् मृदु मृदु विकसन्ता उन्मिषदन्तवन्तौ वदनपतितकेशौ दृश्यपादाब्जदेशौ भुजगलितकरान्तव्यालगत्कङ्कणाङ्कौ मतिमकरतमुच्चैः पश्यतां विश्वनृणाम्। अनुसरति जनौघे कौतुकव्याकुलाक्षे किमपि कृतनिनादं व्याहसन्तौ द्रवन्तौ वलितवदन पद्मं पृष्ठतो दत्तदृष्टे किमिव न विदधाते कौतुकं वासुदेव। द्रुतगतिषु पतन्तौ उत्थितौ लिप्तपङ्कौ दिवि मुनिभिरपङ्कैः सस्मितं वन्द्यमानौ द्रुतमत जननीभ्यां सानुकम्पं गृहीतौ मुहुरपि परिरब्धौ द्राग्युवां चुम्बितौ च श्रुतकुचभरमङ्के धारयन्ति भवन्तं तरलमति यशोदा स्तन्यदा धन्य धन्या कपटपशुपमध्ये मुग्धहासाङ्कुरं ते दशनमुकुलहृद्यं वीक्ष्य वक्त्रं जकर्ष। तदनुचरणचारी दारकैः साकमारान् निलयततिषु केलन् बालचापल्यशाली भवनशुकविडालान् वत्सकांशानुधावन् कथमपि कृतहासैर्गोपकैर्वारितो भूः। हलधरसखितस्त्वं यत्र यत्रोपयातः विवशपतितनेत्रास्तत्र तत्रैव गोप्यः विगलितगृहकृत्याः विस्मृतापत्यभृत्याः मुरहरमुहुरत्यन्ताकुला नित्यमासन्। प्रतिनवनवनीतं गोपिका दत्तमिच्छन् कलपदमुपगायन् कोमलं क्वापि नृत्यन् सदय युवति लोकैरर्पितं सर्पिरश्नन् क्वचन नव विपक्वं दुग्धमप्यापिबस्त्वं मम खलु बलिगेहे याचनं जातमास्ताम् इह पुनरबलानामग्रतो नैव कुर्वे इति विहितमतिः किं देव सन्त्यज्य याञ्चां दधिघृतमहरस्त्वं चारुणा चोरणेन तव दधिघृतमोषे घोष योषा जनानाम् अभजत हृदि रोषो नावकाशं न शोकः हृदयमपि मुषित्वा हर्ष सिन्धौ न्यदास्त्वं सममशमय रोगान् वातगेहादिनाथ। शाकाग्रेत विदुं विलोक्य फलमित्यम्बां च तातं मुहुः सम्प्रात्यात तदा तदीय वचसा प्रोक्षिप्त बाहौ त्वयि चित्रं देव शशी सते करमगात् किं ब्रूमहे सम्पतः ज्योतिर्मण्डलपूरिता किल वपुः प्रागा विराड् रूपतां किं किं बतेदमिति सम्भ्रमभाजमेनं ब्रह्मानवेक्षणममुं परिमज्यतातं मायां पुनस्तनयमोहमयीं वितन्वन् आनन्दचिन्मय जगन्मय पाहि रोगात्। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। दशकं 46 ஸ்ரீகிருஷ்ணஸ்ய வதனே யசோதையா லோகானாம் தர்ஷனம். கண்ணனின் வாயில் யசோதை பிரபஞ்சம் பார்த்தது. அயி தேவ புரா கில த்வயி ஸ்வயமுத்தானசயே ஸ்தனந்தயே பரிஜృంభணதோ व्यपावृते வதனே விஸ்வமச்சஷ்டவல்லவி புனரப்யத பாலகைः समं त्वयि लीला निरते जगत्पते फलसञ्चय वञ्चन कृदा तव मृद्भोजनमूचुरर्भकाः। अयि ते प्रलयावधौ विभो क्षितितो यादि समस्तभक्षिणः मृदुपाषणतो रुजा भवेदिति भीता जननी चुकोपसा। अयि दुर्विनयात्मकत्वया किमु मृत्सा बत वत्स भक्षिता इति मातृगिरं चिरं विभो विततां त्वं प्रतिजज्ञिषे हसन्। अयि ते सकलैर्विनिश्चिते विमतिश्चेद्वदनं विदार्यताम् इति मातृविभर्त्सनाभिः। भर्त्सितो मुखम् विकसत्पद्मनिभं व्यधारयः। अपि मृल्लवदर्शनोत्सुकां जननीं तां बहु तर्पयन्निव पृथिवीं निखिलां न केवलं भुवनान्यप्यखिलान्यदीदृशः। कुहचिद्वनमम्बुधिः क्वचित् क्वचिदभ्रं कुहचिद्रसातलं मनुजादनुजा क्वचित् सुराददृशे किं न तदा त्वदानने। कलशाम्बुदिशायिनं पुनः परवैकुण्ठपदादिवासिनं स्वपुरस्य निजार्भकात्मकं कतिधा त्वां न ददर्श सा मुखे। विकसद्भुवने मुकोदरे ननु भूयोऽपि तथा विधाननः अनया स्फुटमीक्षितो भवाननवस्थां जगतां बतातनो धृततत्त्वधियं तदा क्षणं जननीं तां प्रणयेन मोहयन् स्तनमम्बदिशेत्युपासजन् भगवन् अद्भुत बाल पाहि मां। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। தசகம் 47 உலூக்கல பந்தனம் உரலில் கண்ணனை கட்டுதல். ஏகதா ததிவி மாதகாரிணி மாதரம் சமுபசேதிவான் பவான் சன்யலோலுபதயா நிவாரயன் அங்கமேத்யபபிவான் பயோதரௌ அர்த்தபீத குஜ குட்மலே த்வயி ஸ்னிக்தஹாச மதுராணனாம்புஜே துக்தமீஷதகனே பரிஸ்ருதம் தர்த்துமாஷு ஜனனி ஜகாமதே. சாமி பீதரசபங்க சங்கத क्रोधभार परिभूत चेतसा मन्थदण्डमुपगृह्य पाटितं हन्त देव दधिभाजनं त्वया उच्चलध्वनितमुच्चकैस्तदा सन्निशम्य जननी समादृता त्वद्यशो विसरबद्धदर्श सा सद्य एव दधि विस्तृतं क्षितौ वेदमार्गपरिमार्गितं ऋषा त्वामवीक्ष्य परिमार्गयन्त्यसौ सन्ददर्श सुकृतिन्युलोकले दीयमान नवनीतमोतवे त्वां प्रगृह्य बत भीतिभावना बासुरानन सरोजमाशु सा रोषरोषितमुखी सखी पुरो बन्धनाय रशनामुपाददे। बन्धुमिच्छति यमेव सज्जनस्तं भवन्तमयि बन्धुमिच्छति सा नियुज्य रशना गुणान् बहून् द्व्यङ्गुलोणमखिलं किलैक्षत विस्मितोत्स्मित सखे जनेक्षितां स्विन्न सन्नवपुषं निरीक्ष्यतां नित्यमुक्तवपुरप्यकोहरि बन्धमेव कृपयान्वमन्यताः स्थीयतां चिरमुलूकले कलेत् आगता भवनमेव सा यदा प्रागुलूकलबिलान्तरे तदा सर्पिरर्पितमदन्नवास्थिताः। यद्यपाश सुगमो विभो भवान् संयतः किमु सपाशयानया एवमादिदिविजैरभिष्टुतो वातनाथ परिपाहि मां गदात्। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। दशकं 48 नलकूबर मणिग्रीवयोः शापमोक्षः नलकूबर मणिग्रीव शाप विमोचनम्। मुदा सुरौघैस्त्वमुदार सम्मदैः उदीर्य दामोदर इत्यभिष्टुतः मृदुदरस्वैरमुलूकले लगन् अदूरतो द्वौ ककुबावुदैक्षताः। कुबेरसूनुर्नलकूबराभिदः परो मणिग्रीव इति प्रतां गतः महेश सेवादिगतश्रियोन्मदौ चिरं किल त्वद्विमुखावकेलताम्। सुरापगायां किल तौ मदोत्कटौ सुरापगायद्बहुयौवतावृतौ विवाससौ केलि परौ स नारदः भवत्पदैकप्रवणो निरैक्षत। भिया प्रियालोकमुपातवाससं पुरो निरीक्ष्यापि मदान्धचेतसौ इमौ भवद्भक्त्युपशान्ति सिद्धये मुनिर्जगौ शान्तिमृते कुतः सुखम्। युवामवाप्तौ ककुबात्मतां चिरं हरिं निरीक्ष्यात पदं स्वमाप्नुतम् इति ऋतौ तौ भवदीक्षणस्पृहां गतौ व्रजान्ति ककुबौ बभूवतुः। अतन्द्रमिन्द्रद्रुयुगं तथाविधं समेयुषामन्तरगामिना त्वया तिरायितो लोकलरोदनिर्दुतौ चिराय जीर्णौ परिपातितौ तरु। अबाजिशाकिद्वितयं यदा त्वया तदैव तद्गर्भतलान्निरेयुषा महात्विषायक्षयुगेन तत्क्षणादबाजि गोविन्द भवानपि स्तवैः। इकान्यभक्तोऽपि समेष्यति क्रमाद् भवन्तमेतौ खलु रुद्रसेवकौ मुनिप्रसादाद् भवदङ्घ्रिमागतौ गतौ वृणानौ खलु भक्तिमुत्तमाम्। ततस्तरुदारणदारुणारव प्रकम्पि सम्पातिनि गोपमण्डले विलज्जितत्वज्जननी मुखेक्षिणा व्यमोक्षि नन्देन भवान् विमोक्षदः। महीरुकोर्मध्ये गतो बतार्बको हरिः प्रभावादपरीक्षतोऽधुना इति ब्रुवाणैर्गमितो गृहं भवान् मरुत्पुराधीश्वर पाहि मां गदात्। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। दशकं 49 बृन्दावन प्रवेशः। भवत्प्रभावा विदुराहि गोपास्तरुप्रपातादिकमत्र गोष्ठे अहेतुमुत्पातगणं विशङ्क्य प्रयातुमन्यत्र मनोवितेनुकु तत्रोपनन्दाभिद गोपवर्यः जगौ भवत्प्रेरणयैव नूनम् इतः प्रतीच्यां विपिनं मनोज्ञं बृन्दावनं नाम विराजतीति बृहद्वनं तत्खलु नन्दमुख्याः विदाय गौष्ठीन मतक्षणेन त्वदन्वितत्वज्जननी निविष्ट गरिष्ठयानानुगता विचेलुः अनो मनोज्ञध्वनिधेनुपाली कुरप्रणादान्तरतो वधूभिः भवद्विनोदालपिताक्षराणि प्रपीयनाज्ञायत मार्गदैर्घ्यं निरीक्ष्य वृन्दावनमीश नन्दत्प्रसूनकुन्दप्रमुखद्रुमौघम् अमोदताशाद्वलसान्द्रलक्ष्म्या हरिन्मणिकुट्टिमपुष्टशोभम् नवाकनिर्व्यूढनिवासभेदेष्वशेषगोपेषु सुखासितेषु वनश्रियं गोपकिशोरपाली विमिश्रितः पर्यगलोकतास्त्वम् अरालमार्गागतनिर्मलापामरालपूजाकृतनर्मलापां निरन्तरस्मेर सरोजवक्त्रां कलिन्दकन्यां समलोकयस्त्वं मयूरकेकाशतलोभनीयं मयूखमाला शबलं मणीनां विरिञ्च लोकस्पृशमुच्च शृङ्गैर्गिरिञ्च गोवर्धनमैक्षतास्त्वं समं ततो गोपकुमारकैस्त्वं समं ततो यत्र वनान्तमागाः ततस्ततस्तां कुटिलामपश्यक कलिन्दजां राघवतीमिवैकां तथा विदेस्मिन् विपिने पशव्ये समुत्सुको वत्सगणप्रचारे चरन् स रामोत कुमारकैस्त्वं समीरगेहाधिप पाहि रोगात्। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। दशकं 50 வத்சாசுர பகாசுரயோகோ வதக. வத்சாசுரனின் வதமும் பகாசுரனின் வதமும். தரள மது கிருத்விருந்தே பிருந்தாவனேத மனோகரே பசுபசிஷுபிः சாக்கம் வத்சானுபாலனலோலுபக ஹலதர சகோ தேவ ஸ்ரீமன் விசேரித தாரயன் கவல முரளி வேத்ரம் நேத்ராபிராம தனுத்யுதிஹி விஹித ஜகதி ரக்ஷம் லக்ஷ்மீகராம்புஜலாலிதம் ददति चरणद्वन्द्वं वृन्दावने त्वयि पावने किमिव न बभौ सम्पत् सम्पूरितं तरुवल्लरी सलिलधरणी गोत्रक्षेत्रादिकं कमलापते विलसदुलपे कान्तारान्ते समीरणशीतले विपुलयमुनातीरे गोवर्धनाचलमूर्धसु ललितमुरलीनादः सञ्चारयन् खलु वात्सकं क्वचन दिवसे दैत्यं वत्साकृतिं त्वमुदैक्षताः रभस विलसत्पुच्छं विच्चायतोऽस्य विलोकयन् किमपि वलितस्कन्दं रन्ध्रप्रतीक्षमुदीक्षितं तमत चरणे बिभ्रत् विभ्रामयन् मुहुरुच्चकैः कुखचन महावृक्षे चिक्षेपित क्षतजीवितं निपतति महादैत्ये जात्या दुरात्मनि तत्क्षणं निपतन जवक्षुण्णक्षोणीरुहक्षतकानने दिवि परिमिलद्बृन्दारकाकुसुमोत्करैः शिरसि भवतो हर्षाद् वर्षन्ति नाम तदा हरे सुरभिलतमामूर्धन्यूर्ध्वं कुतः कुसुमावली निपतति तवेत्युक्तो बालैः सखेलमुदैरयः झटिति धनुजक्षेपेणोर्ध्वं गतस्तरुमण्डलात् कुसुमनिकरः सोऽयं नूनं समेति शनैरिति क्वचन दिवसे भूयो भूयस्तरे परुषा तपे तपनतनया पातः पातुं गता भवदादयः चलितगरुतं प्रेक्षामासुर्बकं खलु विस्मृतं क्षितिधरगरुच्छेदे कैलासशैलमिवापरं पिबति सलिलं गोपव्राते भवन्तमभिद्रुतः सकिल निगिलन्नग्निप्रख्यं पुनर्द्रुतमुद्वमन् दलयितुमगात्रोट्या कोट्या तदाशु भवान् विभो कलजनभिदा चुञ्चुश्चञ्चु प्रगृह्य ददारतम्। सपदि सहजां सन्द्रष्टुं वामृतां खलु पूतनाम् अनुजमगमप्यग्रे गत्वा प्रतीक्षितुमेव वा शमणनिलयं याते तस्मिन् बके सुमनो गणे किरति सुमनो वृन्दं वृन्दावनाद् गृहमय्यताः। ललितमुरलीनादं दूरान्निशम्य वधूजनैः त्वरितमुपगम्य राधारूढ मोदमुदीक्षितः। जनित जननी नन्दानन्द समीरण मन्दिर प्रथितवसते शौरे दूरीकुरुष्व ममामयान्। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। दशकम् 51 अगासुर निग्रहः वनभोजनं च। कदाचन व्रज शिशुभिः समं भवान् वनाशने विहितमतिः प्रगीतरां समावृतो बहुतर वत्समण्डलैः सते मणैर्निरगमदीशजेमणैः विनिर्यतस्तव चरणाम्बुजद्वयादुदञ्चितं त्रिभुवन पावनं रजक महर्षयः पुलकधरैः कलेबरैः उदूहिरे धृतभवदीक्षणो प्रचारयत्यविरलशाद्वले तले पशून् विभो भवति समं कुमारकैः। अगासुरोण्यरुणदगाय वर्तनीं भयानकः सपदि शयानकाकृतिः महाचल प्रतिमतनोर्गुहानिभ प्रसारित प्रतितमुखस्य कानने मुकोदरं विकरण कौतुकागताः कुमारका किमपि विदूरगे त्वयि प्रमादतः प्रविशति पन्नगोदरं क्व तत्तनौ पशुपकुले सवात्सके विदन्निदं त्वमपि विवेशित प्रभो सुहृज्जनं विशरणमाशु रक्षितुं गलोदरे विपुलित वर्ष्मणा त्वया मकोरगे लुटति निरुद्ध मारुते द्रुतं भवान् विदलित कण्ठमण्डलो विमोचयन् पशुप पशून् विनिर्ययौ क्षणं दिवि त्वदुपगमात्तमास्थितं मकासुर प्रभव मखो मखो मखत् विनिर्गते त्वयि तु निलीनमञ्जसा नभस्थले नृतुरतो जगुस्सुराका सविस्मयैः कमलभवादिभिः सुरैः अनुद्रुतस्तदनुगतः कुमारकैः दिने पुनस्तरुणदशामुपेयुषे स्वकैर्भवानतनुत भोजनोत्सवम् विषाणिकामपि मुरलीं नितम्बके निवेशयन् कमलधरः कराम्बुजे प्रकाशयन् कलवचनैः कुमारकान् बुभोजित त्रिदशगणैर्मुदानुतक सुकाशनन्त्विह तव गोपमण्डले मकाशनात् प्रियमिव देवमण्डले इति स्तुतस्त्रिदशवरैर्जगत्पते मरुत्पुरी निलय गदात् प्रपाहि मां। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। दशकम् 52 ब्रह्मगर्व शमनं ब्रह्मणि गर्वभङ्गम् अन्यावतारणिकरेषु अनिरीक्षितं ते भूमातिरेकमभिवेक्ष्य तदागमोक्षे ब्रह्मा परीक्षितुमनः परोक्षभावं निन्येत वत्सकगणान् प्रवितत्य मायां वत्सानवीक्ष्य विवशे पशुपोत्करे तान् आनेतु कामयिव दातृमतानुवर्ती त्वं सामि भुक्तकवलो गतवां तदानीं भुक्तां स्थिरोदित सरोज भवः कुमारान् वत्सायितस्तदनुगोपगणायितस्त्वं शिक्यादिभाण्डमुरली गवलादिरूपक प्राग्वद्विकृत्य विपिनेषु चिराय सायं त्वं माययात बहुधा व्रजमाययात त्वामेव शिक्य गवलादिमयं ददानक भूयस्त्वमेव पशुवत्सक बालरूपक गोरूपिणीभिरपि गोपवधूमयीभिः आसादितोऽसि जननीभिरतिप्रकर्षात् जीवं हि किञ्चिदभिमानवशात् स्वकीयं मत्वा तनूज इति रागभरं वहन्त्यक आत्मानमेव तु भवन्तमवाप्य सूनुं प्रीतिं ययुन्न कियतीं वनिताश्च गावक एवं प्रतिक्षण विजृम्भित हर्षभार निःशेष गोपगणलालित भूरिमूर्तिं त्वामग्रजोऽपि बुबुधे किल वत्सरान्ते ब्रह्मात्मनोरपि महान् युवयोर्विशेषः वर्षावधौ नव पुरातन वत्सपालान् दृष्ट्वा विवेकमसृणे द्रुहिणे विमूढे प्रादीदृशः प्रतिनवान् मकुटाङ्गदादि भूषां चतुर्भुजयुजः सजलाम्बुदाभान् प्रत्येकमेव कमला परिलालिताङ्गान् भोगीन्द्र भोगशयनान् नयनाभिरामान् लीलानिमीलितदृशः सनकादियोगे व्यासेवितान् कमलभूर्भवतो ददर्श नारायणाकृतिमसङ्ख्यतमां निरीक्ष्य सर्वत्र सेवकमपि स्वमवीक्ष्य दातृ। माता मायानिमग्नहृदयो विमुमोह यावद् एको बभूवित तदा कबलार्धपाणिः नश्यन्मदे तदनु विश्वपतिं मुहुस्त्वां नत्वा च नूतवति दातरि दामयाति पोतैः समं प्रमुदितैः प्रविशन्निकेतं वातालयाधिप विभो परिपाहि रोगात्। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। दशकम् 53 धेनुकासुर वधः। अतीत्य बाल्यं जगतां पते त्वम् उपेत्य पौगण्डवयो मनोज्ञम् उपेक्ष्य वत्सावनमुत्सवेन प्रावर्तता गोगणपालनायाम् उपक्रमस्यानुगुणैव सेयं मरुत्पुराधीश तव प्रवृत्तिः गोत्रापरित्राणकृतेव तेन तदेव देवारभतास्तदाय कदापि रामेण समं वनान्ते वनश्रियं वीक्ष्य चरन् सुखेन श्रीदामनाम्नः स्वसखस्य वाचा मोदादगाधेनुककाननं त्वम् उत्तालतालीनिवहे त्वदुक्त्या बलेन दूतेत बलेन दोर्भ्यां मृदुः करश्चाभ्यपतत्पुरस्तात् फलोत्करो धेनुकदानवोऽपि समुद्यतो दैनुकपालने कथं वदं दैनुकमद्य कुर्वे इतीव मत्वा ध्रुवमग्रजेन सुरौघयोद्धारमजीगणस्त्वं तदीयभृत्यानपि जम्बुकत्वेन उपागतानग्रज संयुतस्त्वं जम्बूफलानीव तदा निरास्त स्थालेषु केलन् भगवन् निरास्तः विनिघ्नति त्वय्यत जम्बुकौघं सनामकत्वात् वरुणस्तदानीं भयाकुलो जम्बुकनामधेयं श्रुतिप्रसिद्धं प्यदितेति मन्ये तवावतारस्य फलं मुरारे सञ्जातमद्येति सुरैर्नुतस्त्वं सत्यं फलं जातमिहेतिहासे बालैः समं तालफलान्यभुङ्क्ताः मधुद्रवसृन्ति बृहन्ति तानि फलानि मेदो बरबृन्ति भुक्त्वा तृप्तैश्च दृप्तैर्भवनं फलौघं वहद्भिरागः खलु बालकैस्त्वं हतो हतो धेनुक इत्युपेत्य फलान् यदद्भिर्मधुराणि लोकैः जयेति जीवेति नुतो विभो त्वं मरुत्पुराधीश्वर पाहि रोगात्। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। दशकम् 54 कालीय विषबाधितानां गो गोपानाम् उज्जीवनं कालीय मर्दनं त्वत्सेवोत्कसौभरिर्नाम पूर्वं कालिन्द्यन्तर्द्वादशाब्दं तपस्यन् मीनव्राते स्नेहवान् भोगलोले साक्ष्यं साक्षादैक्षताग्रे कदाचित् त्वद्वाहं तं सक्षुदं तृक्षसूनुं मीनं कञ्चिज्जक्षतं लक्षयन् सख तप्तश्चित्ते शप्तवानत्र चेत्त्वं जन्तून् भोक्ता जीवितं चापि मोक्ता तस्मिन् काले कालियक्ष्वेलदर्पात् सर्पाराते कल्पितं भागमश्नन् तेन क्रोधात् त्वत्पदाम्बोजभाजा पक्षक्षिप्तस्तद्दुरापं पयोगात् घोरे तस्मिन् सूरजानीरवासे तीरे वृक्षार्विक्षताक्ष्वेलवेगात् पक्षिव्राताः पेतुरभ्रे पतन्तः कारुण्यार्द्रं त्वन्मनस्तेन जातम् काले तस्मिन्नेकदा सीरपाणिं मुक्त्वा याते यामुनं काननान्तं त्वय्युद्दाम ग्रीष्म भीष्मोष्मतप्ता गोगोपाला व्यापिबन् क्ष्वेलतोऽयं नश्यज्जीवान् विच्युतान् क्ष्मातलेतान् विश्वान् पश्यन्नच्युतत्वं दयार्द्रक प्राप्योपान्तं जीवयामासि तद्राक् पीयूषाम्बो वर्षिभिः श्रीकटाक्षैः किं किं जातो हर्षवर्षातिरेकः सर्वाङ्गेष्वित्युत्थिता गोपसङ्गाः दृष्ट्वाग्रे त्वां त्वत्कृतं तद्विदन्तः त्वामालिङ्गन् दृष्टनानाप्रभावाः गावश्चैवं लब्धजीवाः क्षणेन। स्फीतानन्दास्त्वां च दृष्ट्वा पुरस्तात् द्रागाववृः सर्वतो हर्षबाष्पं व्यामुञ्चन्त्यो मन्दमुद्यन्निनादाः रोमाञ्चोऽयं सर्वतो नः शरीरे भूयस्यन्तः काचिदानन्दमूर्च्छा आश्चर्योऽयं क्ष्वेलवेगो मुकुन्देति उक्तो गोपैर्नन्दितो वन्दितो भूः। एवं भक्तान् मुक्तजीवानपि त्वं मुग्धापाङ्गैरस्तरोगांस्तनोषि तादृग्भूतस्फीतकारुण्यभूमा रोगात्पाया वायुगेहादिनाथ। श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। தசகம் 55 காளியம் மர்தனம் காளியனின் கர்வபங்கம். அத்தவாரிணி கோரதரம் பணினம் பிரதிவாரயிதும் கிருததீர்பகவன் द्रुतमारिततीरगणीपतरुं विषमारुतशोषितपर्णचयम् अधिरुह्य पदाम्बुरुहेण च तं नवपल्लवतुल्यमनोज्ञरुचा ह्रदवारिणि दूरतरं न्यपतः परिगुणितघोरतरङ्गगणे भुवनत्रयभारभृतो भवतो गुरुभारविकम्पि विजृम्भिजला परिमज्जयति स्म धनुष्शतकं तटिनी झटिति स्फुटघोषवती। अत दिक्षु विदिक्षु परिक्षुभितभ्रमितोदरवारिनिनादवरैः उदकादुदगादुरगाधिपतिस्त्वदुपान्तमशान्तरुषान्दमनाः पणशृङ्गसहस्रविनिष्टमरज्वलदग्निकणोग्रविशाम्बुदरं पुरतः पणिनं समलोकयता बहुशृङ्गिणमञ्जनशैलमिव ज्वलदक्षि परीक्षरदुग्रविषस्वसनोष्मभरः स महाभुजगः। परिदश्य भवन्तमनन्तबलं समवेष्टयदस्फुटचेष्टमहो अविलोक्य भवन्तमताकुलिते तटगामिनि बालकदेनुगणे व्रजगेहतलेऽप्यनिमित्तशतं समुदीक्ष्य गता यमुनां पशुपाः अखिलेषु विभो भवदीयदशाम् अवलोक्य जिहासुषु जीवभरं पणिबन्धनमाशु विमुच्य जवात् उदगम्यतः सजुषा भवता अधिरुह्य ततः पणिराजपणान् नृते भवता मृदुपादरुचा कलशिञ्जितनूपुरमञ्जुमिलत्करकङ्कणसङ्कुलसङ्क्वणितम् जहृषुः पशुपास्तु तुषुर्मुनयो ववृषुः कुसुमाणि सुरेन्द्रगणाः त्वयि नृत्यति मारुतगेहपते परिपाहि समां त्वमदान्तगदात्। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। தசகம் 56 காளிய அனுகிரக ருச்சிர கம்பித குண்டல மண்டல சுச்சிரமீஷண நர்த்தித பன்னகே அமரதாடித துந்துபி சுந்தரம் வியதி காயதி தைவத யௌவதே நமதி யத்யதமுஷ்ய சிரோஹரே பரிவிகாய ததுன்னதமுன்னதம் பரிமதன் பத பங்கருகாச்சிரம் व्यकरता करताल मनोहरं त्वदव भग्न विभुग्न पणागणे गलित शोणित शोणित पातसि पणिपताववसीदति सन्नतास्तदबलास्तव माधव पादयोः अयि पुरैव चिराय परिश्रुत त्वदनुभाव विलीन हृदोहिताः मुनिभिरप्यनवाप्यपतैस्तव नुनुवुरीश भवन्तमयन्त्रितं पणिवधूगण भक्ति विलोकन प्रविकसत्करुणाकुलचेतसा पणिपतिर्भवताच्युत जीवितस्त्वयि समर्पितमूर्तिरवाणम रमणकं व्रजवारिधि मध्यगं पणिरिपूर्ण करोति विरोधिताम् इति भवद्वचनान्यतिमानयन् पणिपतिर्निरगाधुरगैः समं पणिवधूजनदत्तमणिव्रज ज्वलितहारदुकूलविभूषितक तटगतैः प्रमदाश्रुविमिश्रितैः समगता स्वजनैः दिवसावधौ निशि पुनस्तमसा व्रजमन्दिरं व्रजितुमक्षम एव जनोत्करे स्वपति तत्र भवच्चरणाश्रये दवकृशानुररुन्ध समन्ततः प्रबुदितानत पालय पालयेत्युदयदातरवान् पशुपालकान् अवितुमाशु पपात महानलं किमिह चित्रमयं खलु ते मुखं शिखिनिवर्णत एव हि पीतता परिलसत्यधुना क्रिययाप्यसौ इति नुतः पशुपैर्मुदितैर्विभो हर हरे दुरितैः सह मे गदान्। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। दशकम् 57 प्रलम्बासुर वधः। राम सखः क्वापि दिने कामद भगवन् गतो भवान् विपिनं सूनुभिरपि गोपानां धेनुभिरपि संवृतो लसद्वेषक सन्दर्शयन् बलाय स्वैरं बृन्दावनश्रियं विमलां काण्डीरैः सकबालैर्भाण्डीरकम् आगमो वटं क्रीडन् तावत्तावकनिधनस्पृहयालुको गोपमूर्तिरदयालुको दैत्यः प्रलम्बनामा प्रलम्ब बाहुं भवन्तमापेदे जानन्नप्यविजानन् इव तेन समं निबद्ध सौहार्दक वटनिकटे पटु पशुपव्याबद्धं द्वन्द्वयुद्धमारब्धाः गोपान् विभज्य तन्वन् सङ्गं बलभद्रकं भवत्कमपि त्वद्बलबीरं दैत्यं त्वद्बलगतम् अन्वमन्यता भगवन् कल्पितविजेतृवकणे समरे परयूतगं स्वदयिततरं श्रीरामाणमदत्तः पराजितो भक्तदासतां प्रतयन् एवं बहुषु विभूमन् बालेषु वखत्सु वाह्यमाणेषु रामविजितः प्रलम्बो जहारतं दूरतो भवद्भीत्या त्वद्दूरं गमयन्तं तं दृष्ट्वा हलिनिविहितगरिमबरे दैत्यस्वरूपमागाद्यत् रूपात् स हि बलोऽपि चकितोऽभूत् उच्चतया दैत्यतनोस्त्वन्मुखम् आलोक्य दूरतो रामः विगतभयो दृढमुष्ट्या वृषदुष्टं सपदि पिष्टवाणेनं हत्वा दानववीरं प्राप्तं बलमालिलिङ्गितप्रेम्णा तावन्मिलतोर्युवयोः शिरसि कृता पुष्पवृष्टिरमरगणैः आलम्बो भुवनानां प्रालम्बं निधनमेवमारचयन् कालं विहाय सद्यो लोलम्बरुचे हरे हरे क्लेशान्। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। தசகம் 58 தாவாக்னி மோக்ஷக ரித்து வர்ணனம் ச காட்டுத்தீனின்று விடுதலையும் பருவ வர்ணனையும். துவயி விகரணலோலி பாலஜாலை பிரளம்ப பிரமதன சவிலம்பே தேனவஸ்வைரச்சாராக திருணகுதுக நிவிஷ்டா தூர தூரம் சரந்த்யக கிமபி விபினமைஷி காக்கியமீஷாம் பபூவுகோ அனதிகத நிதாக க்ரௌர்ய விருந்தாவனாத்தாத் பகிரிதமுபயாதா காணனம் தேனவஸ்தாக தவ விரக விஷண்ண ऊष्मलग्रीष्मताप प्रसर विशरदम्बस्याकुलास्तम्भमापुः तदनु सखसखायै दूरमन्विष्य शौरे गलितसरणिमुञ्जारण्य सञ्जातखेदं पशुकुलमभिवीक्ष्य क्षिप्रमाणे तुमारा त्वयि गतवति हि सर्वतोऽग्निर्जृम्भे सकलकरिति दीप्ते घोरबाङ्कार भीमे शिखिनि विहितमार्ग अर्धदग्धा इवार्ताः अकह भुवन बन्धो पाहि पाहीति सर्वे शरणमुपगता स्वां तापकर्तारमेकम् अलमलमतिभीत्या सर्वतो मीलयध्वं दृशमिति तव वाचा मीलिताक्षेषु तेषु क्वणुदवदखनोऽसौ कुत्र मुञ्जाटवी सा सपदि ववृतिरेते कन्तभाण्डीरदेशे जय जय तव माया केयमीशेति तेषां नुतिविरुदितः सोबद्ध नानाविलासक पुनरपि विपिनान्ते प्राचरः पाटलादे प्रसवनिकरमात्र ग्राह्य घर्मानुभावे त्वयि विमुखमिवोचैस्तापभारं वहन्तं तव भजन वदन्तः पङ्कमुच्चोषयन्तं तव भुजवदुदञ्च भूरि तेजः प्रवाहं तपसमयमनैशीर्यामुनेषु स्थलेषु तदनु जलदजालैस्त्वद्वपुस्तुल्यभावे विकसदमल विद्युत्पीतवासो विलासैः सकलभुवन भाजां हर्षदां वर्षवेलां क्षितिधर कुहरेषु स्वैरवासी व्यनैषीः कुहरतलनिविष्टं त्वां गरिष्ठं गिरीन्द्रक शिखिकुलनवकेका काकुभिस्तोत्रकारी स्फुटकुट जगदम्बस्तोम पुष्पाञ्जलिं च प्रविददनुबेजे देव गोवर्धनोऽसौ अथ शरदमुपेतां तां भवद्भक्तचेतो विमलसलिल पूरामाणयन् काननेषु तृणममलवणान्ते चारु सञ्चारयन् गाः पवनपुरपते त्वं देहि मे देह सौख्यम्। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। दशकम् 59 वेणुगान वर्णनं। त्वद्वपुर्नवकलाय कोमलं प्रेमदोहनमशेषमोहनं ब्रह्मतत्त्वपरचिन्मुदात्मकं वीक्ष्य सम्मुमुहुरन्वहं स्त्रियः मन्मतोन्मथितमानसाक्रमा तद्विलोकनरतास्ततस्ततः गोपिकास्तवनसेखिरे हरे काननोपगतिमप्यकर्मुके निर्गते भवति दत्तहृष्टयस्त्वद्गतेन मनसा मृगीक्षणाः वेणुनादमुपकर्ण्य दूरतस्त्वद्विलासकथयाभिरेमिरे। काननातमितवान् भवानपि स्निग्धपादपतले मनोरमे व्यत्यया कलितपादमास्थितः प्रत्यपूरयत वेणुनालिकाम्। मारबाणदुतकेचरीकुलं निर्विकार पशुपक्षिमण्डलं द्रावणञ्च दृशदामपि प्रभो तावकं व्यजनि वेणुकूजितम्। वेणुरन्ध्रतरलाङ्गुलीदलं तालसञ्चलितपादपल्लवं तत्स्थितं तव परोक्षमप्यको संविचिन्त्य मुमुहुर्व्रजाङ्गनाः। निर्विशङ्क भवदङ्गदर्शिनी केचरी मृगान् पशूनपि त्वत्पदप्रणयिकाननं च ता धन्यधन्यमिति नन्वमानयन्। आपिबेयमदरामृतं कदा वेणुभक्तरसशेषमेकदा दूरतो बत कृतं दुराशयेत्याकुला मुकुरिमा समामुखन्। प्रत्यहञ्च पुनरित्तमङ्गणाश्चित्तयोनिजनितादनुग्रहात् बद्धरागविवशास्त्वयि प्रभो नित्यमापुरिह कृत्यमूढताम्। रागस्तावज्जायते हि स्वभावान् मोक्षोपायो यत्नतस्यान्न वा स्यात् तासां त्वेकं तद्वयं लब्धमासीत् भाग्यं भाग्यं पाहि मां मारुतेश। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। दशकम् 60 गोपी वस्त्रापहरणं। मदनातुरचेतसोऽन्वकं भवदङ्घ्रिद्वयदास्य काम्यया यमुना तटसीम्नि सैकतीं तरलाक्ष्यो गिरिजां समाचिचन् तव नाम कथारता समं सुदृशः प्रातरुपागता नदीम् उपहारशतैरपूजयन् दयितो नन्दसुतो भवेदिति इति मासमुपाहितव्रतास्तरलाक्षीरभिवीक्ष्यता भवान् करुणा मृदुलो नदीतटं समयासीत् तदनुग्रहे नियमावसितौ निजाम्बरं तटसीमन्यवमुच्यतास्तदा यमुना जलकेलनाकुलाः पुरतस्त्वामवलोक्य लज्जिताः त्रपयानमिताननास्वतो वनिता स्वम्बरजालमन्तिके निहितं परिगृह्य भूरुहो विटपं त्वं तरसाधिरूढवान् इह तावदुपेत्य नीयतां वसनं वः सुदृशो यतायतम् इति नर्म मृदुस्मिते त्वयि ब्रुवती व्यामुमुखे वधूजनैः। अयि जीवचिरं किशोरणस्तव दासीरवशीकरोषि किं प्रदिशाम्बरमम्बुजीक्षणे त्वदितस्त्वं स्मितमेव दत्तवान् अधिरुह्य तटं कृताञ्जलिः परिशुद्धा स्वगति निरीक्ष्यताः वसनान्यखिलान्यनुग्रहं पुनरेवं गिरमप्यदामुदा विदितं ननु वो मनीषितं वदितारस्त्विह योग्यमुत्तरं यमुना पुलिने सचन्द्रिकाः क्षणदा इत्यबलास्त्वमूचिवान् उपकर्ण्य भवन् मुखच्युतं मधुनिष्यन्ति वचो मृगीदृशः प्रणयादयि वीक्ष्य वीक्ष्यते वदनाब्जं शनकैर्गृहं गताः इति नन्वनुगृह्य वल्लवीर्विपिनान् तेषु पुरेव सञ्चरन् करुणा शिशिरो हरे हर त्वरया मे सकलामयावलिम्। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। श्रीकृष्णपादाम्बुजं मङ्गलं मञ्जुलं कृष्णपादाम्बुजं माङ्गल्यदायकं कृष्णपादाम्बुजं सङ्कटनाशनं कृष्णपादाम्बुजं सन्तोषदायकं कृष्णपादाम्बुजं दुष्टविनाशनं कृष्णपादाम्बुजं शिष्टजनप्रियं कृष्णपादाम्बुजं मुक्तिप्रदायकं कृष्णपादाम्बुजं शक्तिप्रदायकं कृष्णपादाम्बुजं सन्मयं चिन्मयं कृष्णपादाम्बुजं कल्मषनाशनं कृष्णपादाम्बुजं निष्कलं निस्तुलं कृष्णपादाम्बुजं नित्यनिरामयं कृष्णपादाम्बुजं आनन्ददायकं कृष्णपादाम्बुजं आकुलनाशनं कृष्णपादाम्बुजं मोदप्रदायकं कृष्णपादाम्बुजं मोहविनाशनं कृष्णपादाम्बुजं श्रीगुरुवायुपुरेश पादाम्बुजं श्री श्रीदायकं कृष्णपादाम्बुजं नित्यं नमस्करो नित्यं भज भज नित्यं स्मर स्मर कृष्णपादाम्बुजं नित्यं स्मर स्मर कृष्णपादाम्बुजं नित्यं स्मर स्मर कृष्णपादाम्बुजम्।